वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय समसाहूणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनो मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय सवसाहुणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनं मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय समसाहूणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनो मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय सवसाहुणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनं मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय समसाहूणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनो मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय सवसाहुणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनं मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय समसाहूणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनो मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय सवसाहुणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनं मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय समसाहूणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनो मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय सवसाहुणम्, ऐसो पञ्चनमुक्कारो सर्वपापपणासनं मङ्गलाणं च सव्वेसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्। ॐ नमो अरिहन्ताणम्, ॐ नमो सिद्धाणम्, ॐ नमो आयर्याणम्, ॐ नमो उवचायाणम्, नमो लोय समसाहूणम्, ऐसो
पञ्चनमुक्तारो सर्वपापपणासनो मङ्गलाणं च सव्येसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम् अरिहन्ताणं ॐ नमो सिद्धाणं ॐ नमो आयर्याणं ॐ नमो उवझायाणं नमो लोय सवसाहुणं ऐसो पञ्चनमुक्तारो सर्वपावपणासनं मङ्गलाणं च सव्येसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणं ॐ नमो सिद्धाणं ॐ नमो आयर्याणं ॐ नमो उवझायाणं नमो लोय सवसाहुणं ऐसो पञ्चनमुक्तारो सर्वपापपणासनो मङ्गलाणं च सव्येसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणं ॐ नमो सिद्धाणं ॐ नमो आयर्याणं ॐ नमो उवझायाणं नमो लोय सवसाहुणं ऐसो पञ्चनमुक्तारो सर्वपापपणासनं मङ्गलाणं च सव्येसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम् ॐ नमो अरिहन्ताणं ॐ नमो सिद्धाणं ॐ नमो आयर्याणं ॐ नमो उवझायाणं नमो लोय सवसाहुणं ऐसो पञ्चनमुक्तारो सर्वपापपणासनो मङ्गलाणं च सव्येसिं परमं ह वै मङ्गलं परमं ह वै मङ्गलम्